नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं शुकनासोपदेशस्य एकादशभागस्य इत्युक्ते अन्तिमभागस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। बीट शब्दस्यार्थः कः? वेश्यासक्तपुरुषः अथवा कामासक्तपुरुषः। भुजङ्गैः इत्यस्यार्थः कः? बीटपुरुषैः। अन्यपक्षे सर्पैः। राज्ञां सेवकाः कीदृशाः भवन्ति? वृकसदृशाः। वृकशब्दस्यार्थः कः? शृगालाः अथवा इहामृगाः। वनिता शब्दस्यार्थः कः? स्त्री। मदेन अस्यार्थः कः? गर्भेण। अन्यपक्षे मदिरया इत्युक्ते मद्येन। विषयैः इत्यस्यार्थः कः? रूपरसगन्धस्पर्शशब्दैः। किं सर्वान् अपरिहरति सुखं? कामम् इत्यस्यार्थः कः? यः सर्वेषु शास्त्रेषु प्रवीणः सः। कस्य पिता महता प्रयत्नेन संस्कारं दापितवान्? चन्द्रापीडस्य। तरलशब्दस्यार्थः कः? चञ्चलः। धनानि कान् मदयन्ति? चंचलं तथा अज्ञान हृदय जनान्। भवद्गुण संतोष मामेव मुखीकृतवान्। इमां मुक्तिं कः कं प्रयुक्तवान्? शुकनासः चन्द्रापीडं मुखरीकृतवान् इत्यस्यार्थः कः? प्रवर्तितवान्, प्रचोदितवान्, प्रेरितवान् इति। इदमेव च पुनः पुनः अभिधीयसे अत्र। इदं पदेन केशाग्रहणं धनं यौवनम् अनर्थम् अभिधीयसे अस्यार्थः कः? कथ्यसे। लक्ष्मीः कान् खलीकरोति? विद्वांसं ज्ञानवन्तं बलशालिनम् अभिजातं प्रयत्नवतः। सचेतनम् अस्यार्थः कः? ज्ञानवन्तं खलीकरोति अस्यार्थः कः? अखलं खलं करोति इति खलीकरोति नाम पथभ्रष्टं कारयति। दुर्विनीता अस्यार्थः कः? विनयहीना नम्रहीना। अन्ते शुकनासः चन्द्रापीडं कम् आशीर्वादम् अददात्? यथा भवतः पिता तव राज्याभिषेकं कारितवान् तदनु भवान् राजा अभवत्। तथैव भवान् स्वपुत्रस्यापि राज्याभिषेकं कारयिष्यति। यथा पिता त्वत्संस्कारं दत्तवान् तथैव भवानपि त्वत्पुत्रस्य संस्कारं दापयिष्यति। मंगलम सर्वेभ्यः संपादयतु
यथा भवतः पिता सर्वेभ्यः मङ्गलम् अकरोत् वंशानुक्रमानुसारेण यथा भवान् राजा अभवत् तथैव पुत्रमपि मङ्गलार्थं प्रचोदयेत्। भवतः ये वंशजाः आसन् ते यथा राज्यपालनं शासनं च कृतवन्तः तथैव राज्यभारं स्वहस्ते नीत्वा सुष्ठुतया राज्यं पालयतु, शासनं करोतु, शत्रुभ्यः विजयताम्। भवतः ये बन्धुसमूहाः सन्ति तेषां बन्धुसमूहानाम् उन्नत्यर्थं सर्वदा प्रयत्नं करोतु। अभिषेकात् परं दिग्विजयार्थं यात्रां करोतु, परिभ्रमणं करोतु। पिता यथा सप्तद्वीपानि अजयत् तथैव भवान् अपि सप्तद्वीपां वसुमतीं विजयं कुर्यात्। चन्द्रापीडस्य पिता कति द्वीपानि अजयत्? सप्तद्वीपानि। समग्रां वसुधां जेतुं कः चन्द्रापीडम् आशीर्वादम् अददात्? शुकनाशः। शुकनाशः कां समग्रां पृथिवीं जेतुम् आशिषम् अददात्? चन्द्रापीडम्। अयं च ते कालः प्रतापमारोपयितुम्। इयम् उक्तिः कस्य भवति? शुकनाशस्य। अयं च ते कालः प्रतापमारोपयितुम् इत्यत्र ते पदेन कस्य ग्रहणं? चन्द्रापीडस्य। प्रतापशब्दस्यार्थः कः? साहसः अथवा शक्तिः। कीदृशः राजा त्रैलोक्यदर्शी भवति? साहसी राजाः, पराक्रमशाली राजाः, सिद्धाः किम् आदिशन्ति? प्रतापी राजाः एवं त्रिकालदर्शी राजाः भवतु इति। उपशंसा अस्यार्थः कः? विरामः अथवा मौनः। कः वचनम् उपशमितवान्? शुकनाशः। चन्द्रापीडः कथं गृहम् अगच्छत्? चन्द्रापीडः शुकनाशस्य वचनं श्रुत्वा उपदेशामृतेन शरीरं प्रख्यादितवान्। तस्य चक्षुद्वयं विकसितम् अभवत्। शरीरं पवित्रं कृतवान्, मनः परिमार्जितवान्। चन्दनसदृशम् उपदेशं शरीरे लिप्तवान्। अलङ्कारसदृशं शरीरं विभूषितवान्। मुक्तासदृशहृदयान्तकरणं प्रदीप्तं कारितवान्। अतः घटिकाद्वयं स्थित्वा स्वगेहम् अगच्छत्। कादम्बर्याः मङ्गलाचरणं किं? रजोजुषे जन्मनि सत्त्ववृत्तये स्थितप्रजानां प्रलयतमस्पृशे अजाय सर्गस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मने नमः। अत्र रजोजुषो जन्मनि सत्त्ववृत्तये इति भवति। शुकनाशोपदेशः गद्यकाव्यस्य कस्यां कोटौ अंतर्भवति? आख्यायिकायाम्। अद्य एतावत् पर्यन्तम् 11 भागस्य
इत्युक्ते अन्तिमभागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः रघुवंशस्य विषये विषयारम्भं करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।